ఓం శ్రీ గణేశాయ నమః శ్రీ గణేశుని యొక్క ఈ స్తోత్రం విన్నవారికి కష్టాలు బాధలు దరిచేరవు ప్రతి పనిలోనూ ఆటంకాలు తొలగిపోతాయి విజయం మీ సొంతం ఈ గణేశ స్తోత్రం విన్నా చదివినా శత్రునాశనం జరుగుతుంది మనశ్శాంతి లభిస్తుంది కోరిన కోరిక నెరవేరుతుంది सुरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम् गिरागुरुं श्रिया हरिं जयन्ति यत्पदाचकः नमामितं गणाधिपं कृपापयः पयोनिधिम् गिरीन्द्रजामुकाम्बुजाप्रमोददानभास्करम् करीन्द्रवत्रमानतागसङ्गवारणोद्यतम् सरिसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्ज बन्धुबालसन्ततिम् शुकादिमौ निवन्दितम् गकारवाच्यमक्षरम् प्रकाममिष्टदायिनं सकामनं रपङ्क्तये चिकासतम् चितुर्भुजै विकासि पद्मपूजितम् गणाधिपम् नराधिपत्वदायकं स्वराधिलोकनायकं ज्वराधिरोगवारकं निराकृता सुरव्रजम् कराम्बुजोलसृणिं विकारशून्यमानसे हृदा सदा विभाविता मुदा न विज्ञपम् स्रुमापनोदनक्षमं समाहितान्तरात्मानं समाधिभिः सदार्चितं क्षमानिधिं गणाधिपम् रमादवादिपूजितं यमान्तकात्मसम्भवम् नमामि नमामितं विभूतये गणाधिपस्य पञ्चकम् नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पटन्ति ये मुदायुतः भवन्ति दे विदाम्पुरः प्रगीत वैभवा जिरायुषोदिक श्रियसूनवो न संशयः ना वीडियो లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి